श्रीविनायकस्तुतिः विष्णुरुवाच स्तोऽस्ये सुरारिदमनं दमनं रिपूणां वैरिहाणं गजवक्त्रमुदन्तशोभं तं भाति कुन्दहिमशङ्खशशाङ्कदन्तं ताम्राभकान्तिवपुषं रुचिरारुणाभं तां भस्मव्यापितजगच्छशि सूर्यमार्गं गां गच्छतीव मेरुसुरारिहन्तुं तमहं नमामि भगवं प्रमथेश जातं तर्जन्सुरारिभयदन्दनुदर्पहन्तुं ताराभमौक्तिककृतं वनमालग्रीवं वाराहवक्त्रदृढदष्ट्र इवांशुशोभं भृङ्गोपगीतमदगण्डसुसेव्यमानं तमहं नमामि वरदं वरदायकं तं तारारिणं प्रमथ भ्रातृवरं सुरेशं शम्भोर्द्वितीय इव मूर्तिसुचारुवेशं नानाविचित्ररूपशोभितचारुहारं जम्भकान्तकं च तमहं महाप्रमाणं नागेन्द्रभोगकृतशेखरमूर्धिमानं लम्बन्तचारुचमरं रमकायवीर्यं स्तम्भन्तशत्रुवनकान्तमहान्तमन्तं तं मातृयोगिगणमर्चितसुष्टमिष्टं टङ्कारहाररचनादितघण्टशब्दं हुङ्कारकारवरनादघटाकपलापं पङ्काङ्करेणुरजपङ्कजचारुकरवयं चामीकराखचितमरकतसंसेव्यमानं लम्बन्तकर्णपर्णशङ्खं च सुचारुचामरं रक्तास्तनेत्रकर्णायतचारुतुङ्गं गम्भीरगर्जितमहारवमेघशब्दं दण्डाङ्कुशपरशुमेखलसूत्रधारं राराजते सकलपर्वतसानुकण्ठं चण्डातिनूपुरध्वनिमुखं विश्रान्तं तस्मै नमामि सततं जगतो हिताय विघ्नेश्वराय वरदाय वरप्रदाय वामेकहस्तसततं कृतलड्डुकाय सिद्धार्थकं सुरभिगन्धविलेपनाय ब्रह्मेन्द्रचन्द्रवसुशङ्करसंस्तुताय गङ्गाजलौघ इव दानमहाप्रदाय इच्छार्थमीहितफलप्रदाय शिवाय सम्पूजयस्व मम देव शुभं शुभाय विघ्नं विनाशाय प्रभो सुरसिद्धशत्रुं शक्रस्य व्याधितदिवस्य शुभं प्रयच्छ स्तुत्वा तु शक्तितनयं प्रयतेन विष्णो तुष्टः समीहितवरं ददते च तस्य विष्णोस्तवार्थमिदं शैलवरं हरेण सम्प्रेषितो रिपुहराय पुरन्दरस्य मयोच्यतां वद भवान् किमहं करोमि त्रैलोक्यनिर्जितरिपुं त्वमहं ददामि स्तुत्वैवं तदा देवं विष्णुना प्रभविष्णुना तुतुष्टवरदीभूतो विघ्नस्य निधनाय च श्रीशनिवज्रपञ्जरकवचम् ॐ अस्य श्रीशनैश्चरवज्रपञ्जरकवचस्य कश्यपऋषिः अनुष्टुप्छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे जपे विनियोगः नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः ब्रह्मा उवाच शृणुध्वमर्षयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णौ यमानुजः
नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्ष्यः पातु यमभ्राता कुक्षिं पातु सितस्तथा नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान्नाशयते सदा जन्मलग्नास्थितान् दोषान् सर्वान्नाशयते प्रभुः। श्रीनक्षत्रशान्तिस्तोत्रम् कृत्तिका परमा देवी रोहिणी रुचिरानना श्रीमान् मृगशिरा भद्रा आर्द्रा च परमोज्ज्वला पुनर्वसुस्तथा पुष्य आश्लेषाथ महाबला नक्षत्रमातरो घेताः प्रभामाला विभूषिताः महादेवार्चने शक्ता महादेवानुभावितः पूर्वभागे स्थिता हेताः शान्तिं कुर्वन्तु मे सदा मघा सर्वगुणोपेता पूर्वा चैव तु फाल्गुनी उत्तरा फाल्गुनी श्रेष्ठा हस्ता चित्रा तथोत्तमा स्वाति विशाखा वरदा दक्षिणस्थान संस्थिताः अर्चयन्ते यदा कालं देवं त्रिभुवनेश्वरं नक्षत्रमारोह्येतास्तेजसापरिभूषिताः ममापि शान्तिकं नित्यं कुर्वन्तु शिवचोदिताः अनुराधा तथा ज्येष्ठा मूलमृद्धिबलान्वितं पूर्वाषाढा महावीर्या आषाढा चोत्तरा शुभा अभिजिन्नाम नक्षत्रं श्रवणः परमोज्ज्वलः एताः पश्चिमतो विदीप्ता राजन्ते राजमूर्तयः ईशानं पूजयन्त्येताः सर्वकालं शुभान्विताः मम शान्तिं प्रकुर्वन्तौ विभूतिभिः समन्विताः धनिष्ठा शतभिषा च पूर्वा भाद्रपदा तथा उत्तरा भाद्ररेवत्यावश्विनी च महर्धिका भरणी च महावीर्या नित्यमुत्तरतः स्थिताः शिवार्चनपरा नित्यं शिवध्यानैकमानसाः शान्तिं कुर्वन्तु मे नित्यं सर्वकालं शुभोदयाः। विष्णुरुवाच स्तोऽस्ये सुरारिदमनं दमनं रिपूणां वैरिहाणं गजवक्त्रमुदन्तशोभं तं भाति कुन्दहिमशङ्खशशाङ्कदन्तं ताम्राभकान्तिवपुषं रुचिरारुणाभं तां भस्मव्यापितजगच्छसि सूर्यमार्गं गां गच्छतीव मेरुसुरारिहन्तुं तमहं नमामि भगवं प्रमथेश जातं तर्जन्सुरारिभयदं दनुदर्पहन्तुं ताराभमौक्तिककृतं वनमालग्रीवं वाराहवक्त्रदृढदष्ट्र इवांशुशोभं भृङ्गोपगीतमदगण्डसुसेव्यमानं तमहं नमामि वरदं वरदायकं तं तारारिणं प्रमथ भ्रातृवरं सुरेशं शम्भोर्द्वितीय इव मूर्तिसुचारुवेशं नानाविचित्ररूपशोभितचारुहारं जम्भकान्तकं च तमहं महाप्रमाणं नागेन्द्रभोगकृतशेखरमूर्धिमानं लम्बन्तचारुचमरं रमकायवीर्यं स्तम्भन्तशत्रुवनकान्तमहान्तमन्तं तं मातृयोगिगणमर्चितसुष्टमिष्टं टङ्कारहाररचनादितघण्टशब्दं हुङ्कारकारवरनादघटाकपलापं पङ्काङ्करेणुरजपङ्कजचारुकरवर्यं
चामीकराखचितमरकतसंसेव्यमानं लम्बन्तकर्णपर्णशङ्खं च सुचारुचामरं रक्तास्तनेत्रकर्णायतचारुतुङ्गं गम्भीरगर्जितमहारवमेघशब्दं दण्डाङ्कुशपरशुमेखलसूत्रधारं राराजते सकलपर्वतसानुकण्ठं चण्डातिनोपुरध्वनिमुखं विश्रान्तं तस्मै नमामि सततं जगतो हिताय विघ्नेश्वराय वरदाय वरप्रदाय वामेकहस्तसततं कृतलड्डुकाय सिद्धार्थकं सुरभिगन्धविलेपनाय ब्रह्मेन्द्रचन्द्रवसुशङ्करसंस्तुताय गङ्गाजलौघ इव दानमहाप्रदाय इच्छार्थमीहितफलप्रदाय शिवाय सम्पूजयस्व मम देव शुभं शुभाय विघ्नं विनाशाय प्रभो सुरसिद्धशत्रुं शक्रस्य व्याधितदिवस्य शुभं प्रयच्छ स्तुत्वा तु शक्तितनयं प्रयतेन विष्णो तुष्टः समीहितवरं ददते च तस्य विष्णोस्तवार्थमिदं शैलवरं हरेण सम्प्रेषितो रिपुहराय पुरन्दरस्य मयोच्यतां वद भवान् किमहं करोमि त्रैलोक्यनिर्जितरिपुं त्वमहं ददामि स्तुत्वैवं तदा देवं विष्णुना प्रभविष्णुना तुतुष्टवरदीभूतो विघ्नस्य निधनाय च श्रीशनिवज्रपञ्जरकवचम् ॐ अस्य श्रीशनैश्चरवज्रपञ्जरकवचस्य कश्यपऋषिः अनुष्टुप्छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे जपे विनियोगः नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः ब्रह्मा उवाच शृणुध्वमर्षयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्ष्यः पातु यमभ्राता कुक्षिं पातु सितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान्नाशयते सदा जन्मलग्नास्थितान् दोषान् सर्वान्नाशयते प्रभुः श्रीनक्षत्रशान्तिस्तोत्रम् कृत्तिका परमा देवी रोहिणी रुचिरानना श्रीमान् मृगशिरा भद्रा आर्द्रा च परमोज्ज्वला पुनर्वसुस्तथा पुष्य आश्लेषाथ महाबला नक्षत्रमातरो घेताः प्रभामाला विभूषिताः महादेवार्चने शक्ता महादेवानुभावितः पूर्वभागे स्थिता हेताः शान्तिं कुर्वन्तु मे सदा मघा सर्वगुणोपेता पूर्वा चैव तु फाल्गुनी उत्तरा फाल्गुनी श्रेष्ठा हस्ता चित्रा तथोत्तमा
स्वाति विशाखा वरदा दक्षिणस्थानसंस्थिताः अर्चयन्ते यदा कालं देवं त्रिभुवनेश्वरम् नक्षत्रमारोह्येतास्तेजसापरिभूषिताः ममापि शान्तिकं नित्यं कुर्वन्तु शिवचोदिताः अनुराधा तथा ज्येष्ठा मूलमृद्दिबलान्वितं पूर्वाषाढा महावीर्या आषाढा चोत्तरा शुभा अभिजिन्नाम नक्षत्रं श्रवणः परमोज्ज्वलः एताः पश्चिमतो विदीप्ता राजन्ते राजमूर्तयः ईशानं पूजयन्त्येताः सर्वकालं शुभान्विताः मम शान्तिं प्रकुर्वन्तौ विभूतिभिः समन्विताः धनिष्ठा शतभिषा च पूर्वा भाद्रपदा तथा उत्तरा भाद्ररेवत्यामश्विनी च महर्धिका भरणी च महावीर्या नित्यमुत्तरतः स्थिताः शिवार्चनपरा नित्यं शिवध्यानैकमानसाः शान्तिं कुर्वन्तु मे नित्यं सर्वकालं शुभोदयाः। विष्णुरुवाच स्तोऽस्ये सुरारिदमनं दमनं रिपूणां वैरिहाणं गजवक्त्रमुदन्तशोभं तं भाति कुन्दहिमशङ्खशशाङ्कदन्तं ताम्राभकान्तिवपुषं रुचिरारुणाभं तां भस्मव्यापितजगच्छशि सूर्यमार्गं गां गच्छतीव मेरुसुरारिहन्तुं तमहं नमामि भगवं प्रमथेश जातं तर्जन्सुरारिभयदन्दनुदर्पहन्तुं ताराभमौक्तिककृतं वनमालग्रीवं वाराहवक्त्रदृढदष्ट्र इवांशुशोभं भृङ्गोपगीतमदगण्डसुसेव्यमानं तमहं नमामि वरदं वरदायकं तं तारारिणं प्रमथ भ्रातृवरं सुरेशं शम्भोर्द्वितीय इव मूर्तिसुचारुवेशं नानाविचित्ररूपशोभितचारुहारं जम्भकान्तकं च तमहं महाप्रमाणं नागेन्द्रभोगकृतशेखरमूर्धिमानं लम्बन्तचारुचमरं रमकायवीर्यं स्तम्भन्तशत्रुवनकान्तमहान्तमन्तं तं मातृयोगिगणमर्चितसुष्टमिष्टं टङ्कारहाररचनादितघण्टशब्दं हुङ्कारकारवरनादघटाकपलापं पङ्काङ्करेणुरजपङ्कजचारुकरवयं चामीकराखचितमरकतसंसेव्यमानं लम्बन्तकर्णपर्णशङ्खं च सुचारुचामरं रक्तास्तनेत्रकर्णायतचारुतुङ्गं गम्भीरगर्जितमहारवमेघशब्दं दण्डाङ्कुशपरशुमेखलसूत्रधारं राराजते सकलपर्वतसानुकण्ठं चण्डातिनूपुरध्वनिमुखं विश्रान्तं तस्मै नमामि सततं जगतो हिताय विघ्नेश्वराय वरदाय वरप्रदाय वामेकहस्तसततं कृतलड्डुकाय सिद्धार्थकं सुरभिगन्धविलेपनाय ब्रह्मेन्द्रचन्द्रवसुशङ्करसंस्तुताय गङ्गाजलौघ इव दानमहाप्रदाय इच्छार्थमीहितफलप्रदाय शिवाय सम्पूजयस्व मम देव शुभं शुभाय विघ्नं विनाशाय प्रभो सुरसिद्धशत्रुं शक्रस्य व्याधितदिवस्य शुभं प्रयच्छ। स्तुत्वा तु शक्तितनयं प्रयतेन विष्णो तुष्टः समीहितवरं ददते च तस्य विष्णोस्तवार्थमिदं शैलवरं हरेण सम्प्रेषितो रिपुहराय पुरन्दरस्य मयोच्यतां वद भवान् किमहं करोमि त्रैलोक्यनिर्जितरिपुं त्वमहं ददामि स्तुत्वा
श्रुत्वैवं तदा देवं विष्णुना प्रभविष्णुना तुतुष्टवरदीभूतो विघ्नस्य निधनाय च। श्रीशनिवज्रपञ्जरकवचम्। ॐ अस्य श्रीशनैश्चरवज्रपञ्जरकवचस्य कश्यपऋषिः अनुष्टुप् छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे जपे विनियोगः। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमर्षयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्ष्यः पातु यमभ्राता कुक्षिं पातु सितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान्नाशयते सदा जन्मलग्नास्थितान् दोषान् सर्वान्नाशयते प्रभुः। श्रीनक्षत्रशान्तिस्तोत्रम्। कृत्तिका परमा देवी रोहिणी रुचिरानना श्रीमान् मृगशिरा भद्रा आर्द्रा च परमोज्ज्वला पुनर्वसुस्तथा पुष्य आश्लेषाथ महाबला नक्षत्रमातरो घेताः प्रभामाला विभूषिताः महादेवार्चने शक्ता महादेवानुभावितः पूर्वभागे स्थिता हेताः शान्तिं कुर्वन्तु मे सदा मघा सर्वगुणोपेता पूर्वा चैव तु फाल्गुनी उत्तरा फाल्गुनी श्रेष्ठा हस्ता चित्रा तथोत्तमा स्वाति विशाखा वरदा दक्षिणस्थानसंस्थिताः अर्चयन्ते यदा कालं देवं त्रिभुवनेश्वरम् नक्षत्रमारोह्येतास्तेजसापरिभूषिताः ममापि शान्तिकं नित्यं कुर्वन्तु शिवचोदिताः अनुराधा तथा ज्येष्ठा मूलमृद्दिबलान्वितं पूर्वाषाढा महावीर्या आषाढा चोत्तरा शुभा अभिजिन्नाम नक्षत्रं श्रवणः परमोज्ज्वलः एताः पश्चिमतो विदीप्ता राजन्ते राजमूर्तयः ईशानं पूजयन्त्येताः सर्वकालं शुभान्विताः मम शान्तिं प्रकुर्वन्तौ विभूतिभिः समन्विताः धनिष्ठा शतभिषा च पूर्वा भाद्रपदा तथा उत्तरा भाद्ररेवत्यावश्विनी च महर्धिका भरणी च महावीर्या नित्यमुत्तरतः स्थिताः शिवार्चनपरा नित्यं शिवध्यानैकमानसाः शान्तिं कुर्वन्तु मे नित्यं सर्वकालं शुभोदयाः। विष्णुरुवाच स्तोऽस्ये सुरारिदमनं दमनं रिपूणां वैरिहाणं गजवक्त्रमुदन्तशोभं तं भाति कुन्दहिमशङ्खशशाङ्कदन्तं ताम्राभकान्तिवपुषं रुचिरारुणाभं तां भस्मव्यापितजगच्छशि सूर्यमार्गं गां गच्छतीव मेरुसुरारिहन्तुं तमहं नमामि भगवं प्रमथेशजातं तर्जन्सुरारिभयदं दनुदर्पहन्तुं ताराभमौक्तिककृतं वनमालग्रीवं
वाराहवक्त्रदृढदष्ट्र इवांशुशोभम् भृङ्गोपगीतमदगण्डसुसेव्यमानम् तमहं नमामि वरदं वरदायकं तं तारारिणं प्रमथ भ्रातृवरं सुरेशं शम्भोर्द्वितीय इव मूर्तिसुचारुवेशं नानाविचित्ररूपशोभितचारुहारं जम्भकान्तकं च तमहं महाप्रमाणं नागेन्द्रभोगकृतशेखरमूर्धिमानं लम्बन्तचारुचमरं रमकायवीर्यं स्तम्भन्तशत्रुवनकान्तमहान्तमन्तं तं मातृयोगिगणमर्चितसुष्टमिष्टं टङ्कारहाररचनादितघण्टशब्दं हुङ्कारकारवरनादघटाकपलापं पङ्काङ्करेणुरजपङ्कजचारुकरवयं चामीकराखचितमरकतसंसेव्यमानं लम्बन्तकर्णपर्णशङ्खं च सुचारुचामरं रक्तास्तनेत्रकर्णायतचारुतुङ्गं गम्भीरगर्जितमहारवमेघशब्दं दण्डाङ्कुशपरशुमेखलसूत्रधारं राराजते सकलपर्वतसानुकण्ठं चण्डातिनोपुरध्वनिमुखं विश्रान्तं तस्मै नमामि सततं जगतो हिताय विघ्नेश्वराय वरदाय वरप्रदाय वामेकहस्तसततं कृतलड्डुकाय सिद्धार्थकं सुरभिगन्धविलेपनाय ब्रह्मेन्द्रचन्द्रवसुशङ्करसंस्तुताय गङ्गाजलौघ इव दानमहाप्रदाय इच्छार्थमीहितफलप्रदाय शिवाय सम्पूजयस्व मम देव शुभं शुभाय विघ्नं विनाशाय प्रभो सुरसिद्धशत्रुं शक्रस्य व्याधितदिवस्य शुभं प्रयच्छ स्तुत्वा तु शक्तितनयं प्रयतेन विष्णो तुष्टः समीहितवरं ददते च तस्य विष्णोस्तवार्थमिदं शैलवरं हरेण सम्प्रेषितो रिपुहराय पुरन्दरस्य मयोच्यतां वद भवान् किमहं करोमि त्रैलोक्यनिर्जितरिपुं त्वमहं ददामि स्तुत्वैवं तदा देवं विष्णुना प्रभविष्णुना तुतुष्टवरदीभूतो विघ्नस्य निधनाय च श्रीशनिवज्रपञ्जरकवचम् ॐ अस्य श्रीशनैश्चरवज्रपञ्जरकवचस्य कश्यपऋषिः अनुष्टुप्छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे जपे विनियोगः नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः ब्रह्मा उवाच शृणुध्वमर्षयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्ष्यः पातु यमभ्राता कुक्षिं पातु सितस्तथा नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा
कलत्रस्थो गतो वापि सुप्रेतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान्नाशयते सदा जन्मलग्नास्थितान् दोषान् सर्वान्नाशयते प्रभुः। श्रीनक्षत्रशान्तिस्तोत्रम् कृत्तिका परमा देवी रोहिणी रुचिरानना श्रीमान् मृगशिरा भद्रा आर्द्रा च परमोज्ज्वला पुनर्वसुस्तथा पुष्य आश्लेषाथ महाबला नक्षत्रमातरो घेताः प्रभामाला विभूषिताः महादेवार्चने शक्ता महादेवानुभावितः पूर्वभागे स्थिता हेताः शान्तिं कुर्वन्तु मे सदा मघा सर्वगुणोपेता पूर्वा चैव तु फाल्गुनी उत्तरा फाल्गुनी श्रेष्ठा हस्ता चित्रा तथोत्तमा स्वाति विशाखा वरदा दक्षिणस्थान संस्थिताः अर्चयन्ते यदा कालं देवं त्रिभुवनेश्वरम् नक्षत्रमारोह्येतास्तेजसापरिभूषिताः ममापि शान्तिकं नित्यं कुर्वन्तु शिवचोदिताः अनुराधा तथा ज्येष्ठा मूलमृद्दिबलान्वितं पूर्वाषाढा महावीर्या आषाढा चोत्तरा शुभा अभिजिन्नाम नक्षत्रं श्रवणः परमोज्ज्वलः एताः पश्चिमतो विदीप्ता राजन्ते राजमूर्तयः ईशानं पूजयन्त्येताः सर्वकालं शुभान्विताः मम शान्तिं प्रकुर्वन्तौ विभूतिभिः समन्विताः धनिष्ठा शतभिषा च पूर्वा भाद्रपदा तथा उत्तरा भाद्ररेवत्यावश्विनी च महर्धिका भरणी च महावीर्या नित्यमुत्तरतः स्थिताः शिवार्चनपरा नित्यं शिवध्यानैकमानसाः शान्तिं कुर्वन्तु मे नित्यं सर्वकालं शुभोदयाः। विष्णुरुवाच स्तोऽस्ये सुरारिदमनं दमनं रिपूणां वैरिहाणं गजवक्त्रमुदन्तशोभं तं भाति कुन्दहिमशङ्खशशाङ्कदन्तं ताम्राभकान्तिवपुषं रुचिरारुणाभं तां भस्मव्यापितजगच्छशि सूर्यमार्गं गां गच्छतीव मेरुसुरारिहन्तुं तमहं नमामि भगवं प्रमथेशजातं तर्जन्सुरारिभयदन्दनुदर्पहन्तुं ताराभमौक्तिककृतं वनमालग्रीवं वाराहवक्त्रदृढदष्ट्र इवांशुशोभं भृङ्गोपगीतमदगण्डसुसेव्यमानं तमहं नमामि वरदं वरदायकं तं तारारिणं प्रमथ भ्रातृवरं सुरेशं शम्भोर्द्वितीय इव मूर्तिसुचारुवेशं नानाविचित्ररूपशोभितचारुहारं जम्भकान्तकं च तमहं महाप्रमाणं नागेन्द्रभोगकृतशेखरमूर्धिमानं लम्बन्तचारुचमरं रमकायवीर्यं स्तम्भन्तशत्रुवनकान्तमहान्तमन्तं तं मातृयोगिगणमर्चितसुष्टमिष्टं टङ्कारहाररचनादितघण्टशब्दं हुङ्कारकारवरनादघटाकपलापं पङ्काङ्करेणुरजपङ्कजचारुकरवयं चामीकराखचितमरकतसंसेव्यमानं लम्बन्तकर्णपर्णशङ्खं च सुचारुचामरं रक्तास्तनेत्रकर्णायतचारुतुङ्गं गम्भीरगर्जितमहारवमेघशब्दं दण्डाङ्कुशपरशुमेखलसूत्रधारं राराजते सकलपर्वतसानुकण्ठं चण्डातिनोपुरध्वनिमुखं विश्रान्तं तस्मै नमामि सततं जगतो हिताय विघ्नेश्वराय वरदाय वरप्रदाय वामेकहस्तसततं कृतलड्डुकाय
सिद्धार्थकं सुरभिगन्धविलेपनाय ब्रह्मेन्द्रचन्द्रवसुशङ्करसंस्तुताय गङ्गाजलौघ इव दानमहाप्रदाय इच्छार्थमीहितफलप्रदाय शिवाय सम्पूजयस्व मम देव शुभं शुभाय विघ्नं विनाशाय प्रभो सुरसिद्धशत्रुं शक्रस्य व्याधितदिवस्य शुभं प्रयच्छ। स्तुत्वा तु शक्तितनयं प्रयतेन विष्णो तुष्टः समीहितवरं ददते च तस्य विष्णोस्तवार्थमिदं शैलवरं हरेण सम्प्रेषितो रिपुहराय पुरन्दरस्य मयोच्यतां वद भवान् किमहं करोमि त्रैलोक्यनिर्जितरिपुं त्वमहं ददामि। स्तुत्वैवं तदा देवं विष्णुना प्रभविष्णुना तुतुष्टवरदीभूतो विघ्नस्य निधनाय च। श्रीशनिवज्रपञ्जरकवचम्। ॐ अस्य श्रीशनैश्चरवज्रपञ्जरकवचस्य कश्यपऋषिः अनुष्टुप् श्रीशनैश्चर देवता श्रीशनैश्चर प्रीत्यर्थे जपे विनियोगः। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमर्षयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्ष्यः पातु यमभ्राता कुक्षिं पातु सितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान्नाशयते सदा जन्मलग्नास्थितान् दोषान् सर्वान्नाशयते प्रभुः। श्रीनक्षत्र शान्ति स्तोत्रम्। कृत्तिका परमा देवी रोहिणी रुचिरानना श्रीमान् मृगशिरा भद्रा आर्द्रा च परमोज्ज्वला पुनर्वसुस्तथा पुष्य आश्लेषाथ महाबला नक्षत्रमातरो घेताः प्रभामाला विभूषिताः महादेवार्चने शक्ता महादेवानुभावितः पूर्वभागे स्थिता हेताः शान्तिं कुर्वन्तु मे सदा मघा सर्वगुणोपेता पूर्वा चैव तु फाल्गुनी उत्तरा फाल्गुनी श्रेष्ठा हस्ता चित्रा तथोत्तमा स्वाति विशाखा वरदा दक्षिणस्थान संस्थिताः अर्चयन्ते यदा कालं देवं त्रिभुवनेश्वरं नक्षत्रमारोह्येतास्तेजसापरिभूषिताः ममापि शान्तिकं नित्यं कुर्वन्तु शिवचोदिताः अनुराधा तथा ज्येष्ठा मूलमृद्धिबलान्वितं पूर्वाषाढा महावीर्या आषाढा चोत्तरा शुभा अभिजिन्नाम नक्षत्रं श्रवणः परमोज्ज्वलः एताः पश्चिमतो विदीप्ता राजन्ते राजमूर्तयः ईशानं पूजयन्त्येताः सर्वकालं शुभान्विताः मम शान्तिं प्रकुर्वन्तौ विभूतिभिः समन्विताः धनिष्ठा शतभिषा च पूर्वा भाद्रपदा तथा
उत्तराभाद्ररेवत्यामश्विनी च महर्धिका भरणी च महावीर्या नित्यमुत्तरतः स्थिताः शिवार्चनपरा नित्यं शिवध्यानैकमानसाः शान्तिं कुर्वन्तु मे नित्यं सर्वकालं शुभोदयाः। विष्णुरुवाच स्तोऽस्ये सुरारिदमनं दमनं रिपूणां वैरिहाणं गजवक्त्रमुदन्तशोभं तं भाति कुन्दहिमशङ्खशशाङ्कदन्तं ताम्राभकान्तिवपुषं रुचिरारुणाभं तां भस्मव्यापितजगच्छसि सूर्यमार्गं गां गच्छतीव मेरुसुरारिहन्तुं तमहं नमामि भगवं प्रमथेशजातं तर्जनसुरारिभयदन्दनुदर्पहन्तुं ताराभमौक्तिककृतं वनमालग्रीवं वाराहवक्त्रदृढदष्ट्र इवांशुशोभं भृङ्गोपगीतमदगण्डसुसेव्यमानं तमहं नमामि वरदं वरदायकं तं तारारिणं प्रमथ भ्रातृवरं सुरेशं शम्भोर्द्वितीय इव मूर्तिसुचारुवेशं नानाविचित्ररूपशोभितचारुहारं जम्भकान्तकं च तमहं महाप्रमाणं नागेन्द्रभोगकृतशेखरमूर्धिमानं लम्बन्तचारुचमरं रमकायवीर्यं स्तम्भन्तशत्रुवनकान्तमहान्तमन्तं तं मातृयोगिगणमर्चितसुष्टमिष्टं टङ्कारहाररचनादितघण्टशब्दं हुङ्कारकारवरनादघटाकपलापं पङ्काङ्करेणुरजपङ्कजचारुकरवयं चामीकराखचितमरकतसंसेव्यमानं लम्बन्तकर्णपर्णशङ्खं च सुचारुचामरं रक्तास्तनेत्रकर्णायतचारुतुङ्गं गम्भीरगर्जितमहारवमेघशब्दं दण्डाङ्कुशपरशुमेखलसूत्रधारं राराजते सकलपर्वतसानुकण्ठं चण्डातिनूपुरध्वनिमुखं विश्रान्तं तस्मै नमामि सततं जगतो हिताय विघ्नेश्वराय वरदाय वरप्रदाय वामेकहस्तसततं कृतलड्डुकाय सिद्धार्थकं सुरभिगन्धविलेपनाय ब्रह्मेन्द्रचन्द्रवसुशङ्करसंस्तुताय गङ्गाजलौघ इव दानमहाप्रदाय इच्छार्थमीहितफलप्रदाय शिवाय सम्पूजयस्व मम देव शुभं शुभाय विघ्नं विनाशाय प्रभो सुरसिद्धशत्रुं शक्रस्य व्याधितदिवस्य शुभं प्रयच्छ। स्तुत्वा तु शक्तितनयं प्रयतेन विष्णो तुष्टः समीहितवरं ददते च तस्य विष्णोस्तवार्थमिदं शैलवरं हरेण सम्प्रेषितो रिपुहराय पुरन्दरस्य मयोच्यतां वद भवान् किमहं करोमि त्रैलोक्यनिर्जितरिपुं त्वमहं ददामि। स्तुत्वैवं तदा देवं विष्णुना प्रभविष्णुना तुतुष्टवरदीभूतो विघ्नस्य निधनाय च। श्रीशनिवज्रपञ्जरकवचम्। ॐ अस्य श्रीशनैश्चरवज्रपञ्जरकवचस्य कश्यपऋषिः अनुष्टुप्छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे जपे विनियोगः। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमर्षयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं
शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्ष्यः पातु यमभ्राता कुक्षिं पातु सितस्तथा। नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा। ऊरो ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा। द्वादशाष्टम जन्मस्थ दोषान्नाशयते सदा। जन्मलग्नास्थितान् दोषान् सर्वान्नाशयते प्रभुः। श्रीनक्षत्रशान्तिस्तोत्रम्। कृत्तिका परमा देवी रोहिणी रुचिरानना। श्रीमान् मृगशिरा भद्रा आर्द्रा च परमोज्ज्वला। पुनर्वसुस्तथा पुष्य आश्लेषाथ महाबला। नक्षत्रमातरो घेताः प्रभामाला विभूषिताः। महादेवार्चने शक्ता महादेवानुभावितः। पूर्वभागे स्थिता हेताः शान्तिं कुर्वन्तु मे सदा। मघा सर्वगुणोपेता पूर्वा चैव तु फाल्गुनी। उत्तरा फाल्गुनी श्रेष्ठा हस्ता चित्रा तथोत्तमा। स्वाति विशाखा वरदा दक्षिणस्थान संस्थिताः। अर्चयन्ते यदा कालं देवं त्रिभुवनेश्वरं। नक्षत्रमारोह्येतास्तेजसापरिभूषिताः। ममापि शान्तिकं नित्यं कुर्वन्तु शिवचोदिताः। अनुराधा तथा ज्येष्ठा मूलमृद्धिबलान्वितं। पूर्वाषाढा महावीर्या आषाढा चोत्तरा शुभा। अभिजिन्नाम नक्षत्रं श्रवणः परमोज्ज्वलः। एताः पश्चिमतो विदीप्ता राजन्ते राजमूर्तयः। ईशानं पूजयन्त्येताः सर्वकालं शुभान्विताः। मम शान्तिं प्रकुर्वन्तौ विभूतिभिः समन्विताः। धनिष्ठा शतभिषा च पूर्वा भाद्रपदा तथा। उत्तरा भाद्ररेवत्यामश्विनी च महर्धिका। भरणी च महावीर्या नित्यमुत्तरतः स्थिताः। शिवार्चनपरा नित्यं शिवध्यानेकमानसाः। शान्तिं कुर्वन्तु मे नित्यं सर्वकालं शुभोदयाः। विष्णुरुवाच स्तोऽस्ये सुरारिदमनं दमनं रिपूणां। वैरिहाणं गजवक्त्रमुदन्तशोभं। तं भाति कुन्दहिमशङ्खशशाङ्कदन्तं। ताम्राभकान्तिवपुषं रुचिरारुणाभं। तां भस्मव्यापितजगच्छसि सूर्यमार्गं। गां गच्छतीव मेरुसुरारिहन्तुं। तमहं नमामि भगवं प्रमथेश जातं। तर्जन्सुरारिभयदन्दनुदर्पहन्तुं। ताराभमौक्तिककृतं वनमालग्रीवं। वाराहवक्त्रदृढदष्ट्र इवांशुशोभं। भृङ्गोपगीतमदगण्डसुसेव्यमानं। तमहं नमामि वरदं वरदायकं तं। तारारिणं प्रमथ भ्रातृवरं सुरेशं। शम्भोर्द्वितीय इव मूर्तिसुचारुवेशं। नानाविचित्ररूपशोभितचारुहारं। जम्भकान्तकं च तमहं महाप्रमाणं। नागेन्द्रभोगकृतशेखरमूर्धिमानं। लम्बन्तचारुचमरं रमकायवीर्यं। स्तम्भन्तशत्रुवनकान्तमहान्तमन्तं। तं मातृयोगिगणमर्चितसुष्टमिष्टं।
टंकार हार रचनादित घंट शब्दम हुंकार कार वरनाद घटा कपलापम पंकांक रेणुरज पंकज चारु करवयम चामी कराख चितमरकत संसेव्यमानम लंबंत कर्ण पर्ण शंखंच सुचारु चामरम रक्तास्तनेत्र कर्णायत चारु तुंगम गंभीर गर्जित महारवमेघ शब्दम दंडांकुश परशुमेखल सूत्रधारम राराजते सकल पर्वत सानुकंठम चंडातिनोपुरध्वनि मुखं विश्रांतम तस्मै नमामि सततं जगतो हिताय विघ्नेश्वराय वरदाय वरप्रदाय वामेकहस्त सततं कृतलड्डुकाय सिद्धार्थकं सुरभिगन्धविलेपनाय ब्रह्मेन्द्र चंद्र वसुशंकर संस्तुताय गंगाजलौघ इव दान महाप्रदाय इच्छार्थमीहित फलप्रदाय शिवाय संपूजयस्व मम देव शुभं शुभाय विघ्नं विनाशाय प्रभो सुरसिद्धशत्रुं शक्रस्य व्याधितदिवस्य शुभं प्रयच्छ स्तुत्वा तु शक्तितनयं प्रयतेन विष्णो तुष्टः समीहितवरं ददते च तस्य विष्णोस्तवार्थमिदं शैलवरं हरेण सम्प्रेषितो रिपुहराय पुरन्दरस्य मयोच्यतां वद भवान् किमहं करोमि त्रैलोक्यनिर्जितरिपुं त्वमहं ददामि स्तुत्वैवं तदा देवं विष्णुना प्रभविष्णुना तुतुष्टवरदीभूतो विघ्नस्य निधनाय च श्रीशनिवज्रपञ्जरकवचम् ॐ अस्य श्रीशनैश्चरवज्रपञ्जरकवचस्य कश्यपऋषिः अनुष्टुप्-छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे जपे विनियोगः नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः ब्रह्मा उवाच शृणुध्वमर्षयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्ष्यः पातु यमभ्राता कुक्षिं पातु सितस्तथा नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान्नाशयते सदा जन्मलग्नास्थितान् दोषान् सर्वान्नाशयते प्रभुः श्रीनक्षत्र शान्तिस्तोत्रम् कृत्तिका परमा देवी रोहिणी रुचिरानना श्रीमान् मृगशिरा भद्रा आर्द्रा च परमोज्ज्वला पुनर्वसुस्तथा पुष्य आश्लेषाथ महाबला नक्षत्रमातरो घेताः प्रभामाला विभूषिताः महादेवार्चने शक्ता महादेवानुभावितः
पूर्वभागे स्थिता एताः शान्तिं कुर्वन्तु मे सदा मघा सर्वगुणोपेता पूर्वा चैव तु फाल्गुनी उत्तरा फाल्गुनी श्रेष्ठा हस्ता चित्रा तथोत्तमा स्वाति विशाखा वरदा दक्षिणस्थानसंस्थिताः अर्चयन्ते यदा कालं देवं त्रिभुवनेश्वरं नक्षत्रमारोह्येतास्तेजसापरिभूषिताः ममापि शान्तिकं नित्यं कुर्वन्तु शिवचोदिताः अनुराधा तथा ज्येष्ठा मूलमृद्धिबलान्वितं पूर्वाषाढा महावीर्या आषाढा चोत्तरा शुभा अभिजिन्नाम नक्षत्रं श्रवणः परमोज्ज्वलः एताः पश्चिमतो विदीप्ता राजन्ते राजमूर्तयः ईशानं पूजयन्त्येताः सर्वकालं शुभान्विताः मम शान्तिं प्रकुर्वन्तौ विभूतिभिः समन्विताः धनिष्ठा शतभिषा च पूर्वा भाद्रपदा तथा उत्तरा भाद्ररेवत्यामश्विनी च महर्धिका भरणी च महावीर्या नित्यमुत्तरतः स्थिताः शिवार्चनपरा नित्यं शिवध्यानैकमानसाः शान्तिं कुर्वन्तु मे नित्यं सर्वकालं शुभोदयाः।